सुगंधि द्रव्य मंत्र ओम आहेरेवा भोगैः वर्ज्येतिवा हुञ्जायाहेतिं परिवाधमानः हस्तघ्नौ विश्वा वायुनानि विद्वान् पुमान् पुमाग्ं सम्परिपातु विश्वतः धूपमन्त्रौ ॐ धूरसि धूर्बधूर्बन्तं धूर्वतं जोऽस्मान् धूर्बदितं धूर्भयं भयं धूर्वामः देवानामसि मन्नीतमग्गुं शश्नीतमम्मप्रतिमन् जुष्ट ततमं देवहूतं ॐ ब्राह्मणोऽयमुघमा सिद्बाहुराजन्या कृतः ऊरुदस्य यद्वैश्यः वध्व्यागुं शूद्रो अजायत दीपमन्त्रौ ॐ अग्निर्ज्योतिघा ज्योतिष्मान् रुक्मो वर्चसा वर्चस्वान् सहस्रदा असि सहस्रायत्वा ॐ चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा दग्निरजायत नैवेद्यमन्त्रौ ॐ अन्नपदेऽन्नस्य नो देयनमीवस्य शुक्मिणः प्रप्रदातारन्तारिक ऊर्जन्नो धेहि द्विपदे चतुःपदे ॐ नाभ्या आसीदन्तरिक्षगुं शीर्ष्णोद्यौहौ समावर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकाङ्गल्पयन् ताम्बूलमन्त्रः ॐ उदस्मासि यद्रावतस्तुरण्यतः पर्णन्नवेरनुवाति प्रगर्धिनः श्येन श्येवध्रजतो अङ्कसं परिदधिक्राब्णः सहोर्जातरित्रतुः स्वाहा फलमन्त्रः ॐ जाः फलिनिर्जा अफला अपुष्पा जाश्च पुष्पिणीः बृहस्पतिप्रसूदास्तानो मुञ्चत्वग्वं हासाः दक्षिणामन्त्रौ ॐ यद्दत्तं यत्परादानं यत्पूर्दं जाश्च दक्षिणाः तदग्निर्वैश्वकर्मणः स्वर्देवे खुनो दधत ॐ हिरण्यगर्भः समवर्ददाग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीन्द्यामुते मां कस्मै देवाय हविघाभिधेम नीराजनमन्त्राः ॐ जय देवासो दिव्येकादशद्ध
पृथिव्या मध्ये कादहस्थ अप्सुक्षितो महीनैकादशस्थ ते देवासो यज्यमिमञ्जुखद्धम् ॐ आराद्रिवार्धिवगुङ्ग्रज पितुरप्रायिधामभिः दिवः सदागुंसि बृहदि वितिष्ठत आत्वेघम् वर्धते तमः ॐ इदगुं हविः प्रजननम् मे अस्तु दशवीरगुं सर्वागणगुं स्वस्दये आत्मशनि प्रजाशनि पशुशनि लोकसन्न्यभयशनि अग्निः प्रजां बहुलां मे करो त्वन्नं वयोरेदो अस्मा सुधत्ता पुष्पांजलि मंत्रौ ॐ गणानन्द्वा गणपदिग्गुङ्गवामहे प्रियाणान्द्वा प्रियपदिग्वङ्गवामहे निधीनान्द्वा निधिपदिग्वङ्गवामहे वसो मम आहमजानि गर्भधम त्वमजासि गर्भधम् ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्या सन्ना तेहनागम् महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः प्रदक्षिणामन्त्रः ॐ सप्तास्यासन् परिधयस्त्रिः सप्तसमिधाः कृताः देवा यज्यन्तन्वान अवदनन् पुरुषं पशुं पुण्याः वाचनमन्त्राः तत्रादौ पृथिवीस्पर्शः ॐ भूरसि भूमिरस्यादितिरसि विश्वधाय विश्वस्य भुवनस्य धर्त्रे पृथिवीं जच्छ पृथिवीन्द्रगुङ्गः पृथिवीं माहिगुंसेः धान्यप्रक्षेपणमन्त्रः ॐ धान्यमसि धिनुहि देवान् प्राणायद्वो दानायद्वाभ्यानायद्वा दीर्घामनुप्रसीदिमायुगे धान्दवो वः सविता हिरण्यपाणिः प्रतिगृह्णात्वच्छिद्रेण पाणिना चक्षुषेत्वा महीनां पयोसि कलशस्थापनमन्त्रः ॐ आजिघ्रकलशं मह्यात्वा भीषन्त्विन्दवः पुनरूर्जानि वर्धस्वसानः सहस्रं दुग्ध्वारुधार पायस्वदे पुनर्मा भीषदाद्रयीः जलप्रक्षेपणमन्त्रः ॐ वरुणस्योत्तम्भनामादि वरुणस्य
कंभासर्जनीस्ध वरुणस्यरीदधदन्यसि मासीद फलमन्त्रः ॐ जाः फलिनीर्जा अफला अपुष्पाजाश्च पुष्पिणी बृहस्पति प्रसूदास्तानो मुञ्चत्वग्वंहसः पञ्चरत्नमन्त्रः ॐ परिवाजपतिः कबीरग्निर्हव्यान्यक्रमीत दधदरत्नानि दाशुखे हिरण्यमन्त्रः ॐ हिरण्यगर्भः समवर्धदाग्रे भूतस्य दातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुदेमान् कस्मै देवाय हविहाभिधेम गन्धमन्त्रः ॐ त्वां गन्धर्वा अघनस्त्वा मिन्द्रस्त्वां बृहस्पतिः त्वामोघदे सोमो राजा विद्वान्यक्ष्मादमुच्यत ओषधीमन्त्रः ॐ जा ओघधीः सोमराज्ञैर्वह्निः शतविचक्षणाः तासामसि त्वमुत्तमारङ्का मायाशग्गुं हृदे मृत्तिकामन्त्रः ॐ श्योनापृथिवीनो भवानृक्षरानिवेशनि गच्छानः शर्मा सप्रथाः दूर्वामन्त्रः ॐ काण्डात् काण्डात् प्ररोहन्ति परुहाः परुहस्वरे एवानो दूर्बे प्रतनु सहस्रेण शतेन च पञ्चपल्लवमन्त्रः ॐ अश्वत्थेवो निघदनं पर्णेवो भषति क्रीता गोभाज इत्गिला सथजत् सनवथ पूरुहम् धान्यपूर्णमन्त्रः ॐ पूर्णादर्भि परापत सुपूर्णा पुनरापत वश्ने बभिग्रीणाभः इह मूर्जग्गुं शतक्रत आवाहनमन्त्रः ॐ दद्वाजामि ब्रह्मणा बन्धमा नस्तदाशास्ते जजमानोहविर्भिः अहेडमानो वरुणे हवोद्युरुषग्गुं समान आयुः प्रमोघीः पुण्याः वचनमन्त्राः ॐ सविता त्वा सवानाग्गुं सुभतामग्निर्गृहपतीनाग्गुं सोमो बनस्पतीनाम् बृहस्पतिर्वाच इन्द्रो ज्यैष्ठ्याय रुद्रः पशुभ्यो मित्रः सत्यो वरुणो धर्मपतीनाम् ॐ नाददुरक्षाग्गुं सेनापीशा च
स्तरन्ति देवानामोजः प्रथमयज्ञं हेतत जो विवर्धिदाक्षायणज्ञं हिरण्यज्ञं स देवे घोकृणुते दीर्घमायुः समनुख्ये घोकृणुते दीर्घमायुः ॐ उच्चादे जातमन्दसो दिवि सद्भूम्यादे उग्रगुं शर्म महिश्रवा ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदाः पुनीहि मा ॐ जधे मां वाचं कल्याणी मा वदानि जनेभ्यः ब्रह्मराजन्याभ्यागुं शूद्राय चार्जाय च स्वाय चारणाय च प्रियो देवानां दक्षिणायै दातुरिह भूयासमयं मे कामः समृद्ध्यतामुपमादो नमतो ॐ सद्रस्य ऋद्धिरस्य गन्मज्योतिरमृता अभूम दिवं पृथिव्या अध्यारुहामाविदाम देवान् स्वर्ज्योतिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिडनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् कृष्णन्निघाणामुम्म इखाण सर्वलोकम्म इखाण अथ षोडशमातृकामन्त्राः तत्रादौ गौरीमन्त्रः ॐ शर्मास्य वधूदग्गुं रक्षो वधूदा अरादयो द्वितीयास्त्वगसि प्रदित्वादितिर्भेत्तु अद्रिरसि बानस्पतियो ग्रावसि प्रेथो बुध्नाः प्रतित्वादिद्यात् स्वग्वेत्तु पद्मामन्त्रः ॐ पावकानः सरस्वति बाजेभिर्बाजिनीभति जज्यं वष्टुधियावसुः शचीमन्त्रः ॐ निवेशनः सङ्गमनो वसूनां विश्वारूपाभिजष्टे शचीमिः देव इव सविता सत्यधर्मेन्द्रो न तद्धौ समरे पथीनां मा मेधामन्त्रः ॐ मेधां मे वरुणो ददातु मेधामग्निः प्रजापतिः
मेधामिन्द्रजब्बायुश्च मेधां दाता ददातु मे स्वाहा। सावित्री मंत्रः ॐ सविता त्वा सवानाग्ं सुवतामग्निर्गृहपतीनाग्ं सोमो बनस्पतीनाम् बृहस्पतिर्वाच इन्द्रो ज्यैष्ठ्याय रुद्रः पशुभ्यो मित्रः सत्यो वरुणो धर्मपतीनाम् विजया मन्त्रः ॐ प्राणाय स्वाहा पानाय स्वाहा भ्यानाय स्वाहा अम्बे अम्बिके अम्बालिके नमानायति कश्चन सहस्यश्वागाः सुभद्रीगाङ्गाम्बिलवासिनीम्। जया मन्त्रः ॐ बहूनां पिता बहुरस्य पुत्रश्चिच्चाकृणोति समनावगत्य इखुधीः शङ्काः प्रीतनाश्च सर्वाः पृष्ठे निनद्धो जायति प्रसूतः। देवसेना मन्त्रः ॐ इन्द्र आसन्नेता बृहस्पतिर्दक्षिणा दद्याः पुर एतु सोमः देवसेनानामभिभञ्जदीनां जयन्तीनां मरुतो जन्द्वघ्रम्। स्वधा मन्त्रः ॐ पितृभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधायिभ्यः स्वधा नमः अक्षन्न पितरो मीमदन्तपितरोतीत्रिबन्धपितरः पितरः शुन्धध्वम्। स्वाहा मन्त्रः ॐ स्वाहा प्राणेभ्यः साधिपतिकेभ्यः पृथिव्यै स्वाहाग्नये स्वाहान्तरिक्षाय स्वाहा वायवे स्वाहा दिवे स्वाहा सूर्याय स्वाहा। मातृमन्त्रः ॐ अनाधृष्ट्वा पुरस्तादग्ने राधिपत्य आयुर्मेधाः पुत्रवदे दक्षिणत इन्द्रस्याधिपत्ये प्रजां मेधाः सुखदा पश्चाद्देवस्य सविदुराधिपत्ये चक्षुर्मेधा आश्रुतिरुत्तरदो धातुराधिपत्ये रायस्पोघं मेधाः विधृतिरुपरिष्टाद् बृहस्पते राधिपत्य ओजो मेधा विश्वाभ्यामानाष्टट्राभ्यस्पाहि मनोरश्चासि। लोकमातृमन्त्रः ॐ रयिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुज मे प्रभुज मे
पूर्णञ्जमे पूर्णदरञ्जमे कुवयञ्जमे क्षितञ्जमे नञ्जमे क्षुच्चमे यज्येनागल्बन्दाम्मा धृतिमन्त्रः ॐ भद्वरं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जजत्राः स्थिरैरङ्गैस्तुष्टो वाग्ं सस्तनूभिर्भ्यषे महि देवहितं जदायुः पुष्टिमन्त्रः ॐ अङ्गान्यात्मन्भिघजा तदश्विनात्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपगुं शतमानमायुश्चन्द्रेण ज्योतिरमृतं दधानाः तुष्टिमन्त्रः ॐ जातवेदसे सुनवाम सोममरादीयतो निदहादिवेदः सनापर्घददि दुर्गाणि विश्वानामेव सिन्धुं दूरिताद्यग्निः कुलदेवतामन्त्रः ॐ भसोः पवित्रमसि शतधारं भसोः पवित्रमसि सहस्रधारं मा देवस्त्वा सविता पुनादुभसोः पवित्रेण शतधारेण सुप्वाकामधुक्षः